शुभम ज्येष्ठराजं ब्रह्मणस्पदान श्रीमन्योतिभिश्रीद साधन प्रणो देवी सरस्वती वाजे वीरवाजिनीपति दीना विक्रमतु गणेशाय नमः सरस्वती नमः नमः ओम निधनपतये नमः निधनपतांतिकाय नमः उद्वाय नमः उद्वलिंगाय नमः నువ్వు అక్కడే ఉండాలి. हिरण्जाय नमः हिरण्यलिंगाय नमः सुवर्णाय नमः सुवर्णलिंगाय नमः दिव्याय नमः दिव्यलिंगाय नमः भवाय नमः भवलिंगाय नमः सर्वाय नमः सर्वलिंगाय नमः शिवाय नमः शिवलिंगाय नमः परमाय नमः परमलिंगाय नमः आत्माय नमः आत्मलिंगाय नमः एतत् सोमस्य सूर्यस्य सर्वलिंगस्थापयति पाणिमन्त्रं पवित्रं सज्जो जातं प्रपज्जामि सज्जो जाताय वै नमो नमः भवे भवे नाति भवे भव समां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमो बलविकरणाय नमो बलप्रदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अश्रुद्ररूपेभ्यः तर्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्ति सदाशिवो नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः रुद्रं सत्यं परब्रह्मपुरुषं कृष्णपिङ्गलम् उद्धरितं विरूपाक्षमीश्वरूपाय वै नमो नमः सर्वो हेश रुद्रस्तस्मै रुद्राय नमो अस्तु तद्रुदाय प्रशेषसे मीरस्तमाय तभ्यसे ओसेम सन्तमगुङ्कुते सर्वो हेश रुद्रस्तस्मै रुद्राय नमो अस्तु ओम शांति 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 దీనివి ఏమొస్తాయంటే పాజిటివ్ వచ్చింది నెగిటివ్ వచ్చింది అసలు నేను చదివిన మంత్రాలు ఉన్నాయి కదా ఈ మంత్రాలు చదివితే నెగిటివ్ థాట్స్ రాకుండా పాజిటివ్ వచ్చింది. ఈ మంత్రాలు డైలీ చదువుకుంటే చాలా మంచిది. దయ్యాలు భూతాలు ఏమి రాకుండా జాగ్రత్తగా ఉండొచ్చు సేఫ్టీగా.